अथ तच्छोधनादिगणसङ्ग्रहमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः मदनमधुकलम्बा निम्बबिम्बी विशाला मदनमधुकलम्बा निम्बबिम्बी विशाला त्रपुसकुटजमूर्वा देवदाली कृमिघ्नम् त्रपुसकुटजमूर्वा देवदाली कृमिघ्नम् विदुलदहनचित्राः कोशवत्यौ करञ्जः विदुलदहनचित्राः कोशवत्यौ करञ्जः कणलवणवचैला सर्षपाश्चर्दनानि कणलवणवचैला सर्षपाश्चर्दनानि मदनमधुकलम्बा निम्बबिम्बी विशाला त्रपुसकुटजमूर्वा देवदाली कृमिघ्नम् मदनमधुकलम्बा निम्बबिम्बी विशाला त्रपुसकुटजमूर्वा देवदाली कृमिघ्नम् विदुलदहनचित्राः कोशवत्यौ करञ्जः कणलवणवचैला सर्षपाश्चर्दनानि विदुलदहनचित्राः कोशवत्यौ करञ्जः कणलवणवचैला सर्षपाश्चर्दनानि मदनमधुकलम्बा निम्बबिम्बी विशाला त्रपुसकुटजमूर्वा देवदाली कृमिघ्नम् विदुलदहनचित्राः कोशवत्यौ करञ्जः कणलवणवचैला सर्षपाश्चर्दनानि मदनमधुकलम्बा निम्बबिम्बी विशाला त्रपुसकुटजमूर्वा देवदाली कृमिघ्नम् विदुलदहनचित्राः कोशवत्यौ करञ्जः कणलवणवचैला सर्षपाश्चर्दनानि निकुम्भकुम्भत्रिफला गवाक्षी निकुम्भकुम्भत्रिफला गवाक्षी स्नुक्षङ्खिनी नीलिनितिल्वकानि स्नुक्षङ्खिनी नीलिनितिल्वकानि शम्याककम्पिल्लकहेमदुग्धा शम्याककम्पिल्लकहेमदुग्धा दुग्धं च मूत्रं च विरेचनानि दुग्धं च मूत्रं च विरेचनानि निकुम्भकुम्भत्रिफला गवाक्षी स्नुक्षङ्खिनी नीलिनितिल्वकानि निकुम्भकुम्भत्रिफला गवाक्षी स्नुक्षङ्खिनी नीलिनितिल्वकानि शम्याककम्पिल्लकहेमदुग्धा दुग्धं च मूत्रं च विरेचनानि शम्याककम्पिल्लकहेमदुग्धा दुग्धं च मूत्रं च विरेचनानि निकुम्भकुम्भत्रिफला गवाक्षी स्नुक्षङ्खिनी नीलिनितिल्वकानि शम्याककम्पिल्लकहेमदुग्धा दुग्धं च मूत्रं च विरेचनानि निकुम्भकुम्भत्रिफला गवाक्षी स्नुक्षङ्खिनी नीलिनितिल्वकानि शम्याककम्पिल्लकहेमदुग्धा दुग्धं च मूत्रं च विरेचनानि मदनकुटजकुष्ठदेवदाली मदनकुटजकुष्ठदेवदाली मधुकवचादशमूलदारुरासाः मधुकवचादशमूलदारुरासाः यवमिषिकृतवेधनं कुलथा यवमिषिकृतवेधनं कुलथा मधुलवनं त्रिवृतानिरूहणानि मधुलवनं त्रिवृतानिरूहणानि मदनकुटजकुष्ठदेवदाली मधुकवचादशमूलदारुरासाः मदनकुटजकुष्ठदेवदाली मधुकवचादशमूलदारुरासाः यवमिषिकृतवेधनं कुलथा
यवमिषिकृतवेधनं कुलथा मधुलवनं त्रिवृता निरूहणानि मदनकुटजकुष्ठदेवदाली मधुकवचादशमूलदारुरास्नाः यवमिषिकृतवेधनं कुलथा मधुलवनं त्रिवृता निरूहणानि मदनकुटजकुष्ठदेवदाली मधुकवचादशमूलदारुरास्नाः यवमिषिकृतवेधनं कुलथा मधुलवनं त्रिवृता निरूहणानि वेल्लापमार्गव्योषदार्वीसुराला वेल्लापामार्गव्योषदार्वीसुराला बीजं शैरीशं बार्हतं शैग्रवं च बीजं शैरीशं बार्हतं शैग्रवं च सारो माधूकस्सैन्धवं तार्क्ष्यशैलम् सारो माधूकस्सैन्धवं तार्क्ष्यशैलम् त्रुट्यौ पृथ्वीका शोधयन्त्युत्तमाङ्गम् त्रुट्यौ पृथ्वीका शोधयन्त्युत्तमाङ्गम् वेल्लापामार्गव्योषदार्वीसुराला बीजं शैरीशं बार्हतं शैग्रवं च वेल्लापामार्गव्योषदार्वीसुराला बीजं शैरीशं बार्हतं शैग्रवं च सारो माधूकस्सैन्धवं तार्क्ष्यशैलं त्रुट्यौ पृथ्वीका शोधयन्त्युत्तमाङ्गम् सारो माधूकस्सैन्धवं तार्क्ष्यशैलं त्रुट्यौ पृथ्वीका शोधयन्त्युत्तमाङ्गम् वेल्लापामार्गव्योषदार्वीसुराला बीजं शैरीशं बार्हतं शैग्रवं च सारो माधूकस्सैन्धवं तार्क्ष्यशैलं त्रुट्यौ पृथ्वीका शोधयन्त्युत्तमाङ्गम् वेल्लापामार्गव्योषदार्वीसुराला बीजं शैरीशं बार्हतं शैग्रवं च सारो माधूकस्सैन्धवं तार्क्ष्यशैलं त्रुट्यौ पृथ्वीका शोधयन्त्युत्तमाङ्गम् भद्रदारुणतं कुष्ठं भद्रदारुणतं कुष्ठं दशमूलं बलाद्वयम् दशमूलं बलाद्वयम् वायुं वीरतरादिश्च वायुं वीरतरादिश्च विदार्यादिश्च नाशयेत् विदार्यादिश्च नाशयेत् भद्रदारुणतं कुष्ठं दशमूलं बलाद्वयम् भद्रदारुणतं कुष्ठं दशमूलं बलाद्वयम् वायुं वीरतरादिश्च विदार्यादिश्च नाशयेत् वायुं वीरतरादिश्च विदार्यादिश्च नाशयेत् भद्रदारुणतं कुष्ठं दशमूलं बलाद्वयम् वायुं वीरतरादिश्च विदार्यादिश्च नाशयेत् भद्रदारुणतं कुष्ठं दशमूलं बलाद्वयम् वायुं वीरतरादिश्च विदार्यादिश्च नाशयेत् दूर्वानन्ता निम्बवासात्मगुप्ता दूर्वानन्ता निम्बवासात्मगुप्ता गुन्द्राभीरुष्शीतपाकी प्रियङ्गुः गुन्द्राभीरुष्शीतपाकी प्रियङ्गुः न्यग्रोधादिः पद्मकादस्थिरे द्वे न्यग्रोधादिः पद्मकादस्थिरे द्वे पद्मं वन्यं सारिवादिश्च पित्तम् पद्मं वन्यं सारिवादिश्च पित्तम् दूर्वानन्ता निम्बवासात्मगुप्ता गुन्द्राभीरुष्शीतपाकी प्रियङ्गुः दूर्वानन्ता निम्बवासात्मगुप्ता गुन्द्राभीरुष्शीतपाकी प्रियङ्गुः न्यग्रोधादिः पद्मकादस्थिरे द्वे पद्मं वन्यं सारिवादिश्च पित्तम् न्यग्रोधादिः पद्मकादस्थिरे द्वे पद्मं वन्यं सारिवादिश्च पित्तम् दूर्वानन्ता निम्बवासात्मगुप्ता गुन्द्राभीरुष्शीतपाकी प्रियङ्गुः न्यग्रोधादिः पद्मकादस्थिरे
पिनाकी प्रियङ्कुः न्यक्रोधादिः पद्मकादिस्थिरे द्वे पद्मं वन्यं सारिवादिश्च पित्तम् आरग्वधादिरर्कादिः मुष्ककाद्योऽसनादिकः सुरसादिः समुस्तादिः वत्सकादर्बलासजित आरग्वधादिरर्कादिर्मुष्ककाद्योऽसनादिकः सुरसादिः समुस्तादिर्वत्सकादर्बलासजित आरग्वधादिरर्कादिर्मुष्ककाद्योऽसनादिकः सुरसादिः समुस्तादिर्वत्सकादर्बलासजित आरग्वधादिरर्कादिर्मुष्ककाद्योऽसनादिकः सुरसादिः समुस्तादिर्वत्सकादर्बलासजित जीवन्ती काकोल्यौ मेदे द्वे मुद्गमाशपर्ण्यौ च ऋषभकजीवकमधुकं चेति गणो जीवनीयाख्यः जीवन्ती काकोल्यौ मेदे द्वे मुद्गमाशपर्ण्यौ च ऋषभकजीवकमधुकं चेति गणो जीवनीयाख्यः जीवन्ती काकोल्यौ मेदे द्वे मुद्गमाशपर्ण्यौ च ऋषभकजीवकमधुकं चेति गणो जीवनीयाख्यः जीवन्ती काकोल्यौ मेदे द्वे मुद्गमाशपर्ण्यौ च ऋषभकजीवकमधुकं चेति गणो जीवनीयाख्यः विदारि पञ्चाङ्गुलवृष्टिकाली वृष्टिव देवाह्वयशूर्पपर्ण्यः कण्डूकरी जीवनह्रस्वसंज्ञे द्वे पञ्चके गोपसुता त्रिपादी विदारि पञ्चाङ्गुलवृष्टिकाली वृष्टिव देवाह्वयशूर्पपर्ण्यः विदारि पञ्चाङ्गुलवृष्टिकाली वृष्टिव देवाह्वयशूर्पपर्ण्यः कण्डूकरी जीवनह्रस्वसंज्ञे द्वे पञ्चके गोपसुता त्रिपादी कण्डूकरी जीवनह्रस्वसंज्ञे द्वे पञ्चके गोपसुता त्रिपादी विदारि पञ्चाङ्गुलवृष्टिकाली वृष्टिव देवाह्वयशूर्पपर्ण्यः कण्डूकरी जीवनह्रस्वसंज्ञे द्वे पञ्चके गोपसुता त्रिपादी विदारि पञ्चाङ्गुलवृष्टिकाली वृष्टिव देवाह्वयशूर्पपर्ण्यः कण्डूकरी जीवनह्रस्वसंज्ञे द्वे पञ्चके गोपसुता त्रिपादी विदार्यादिरयं हृद्यः ब्रह्मणो वातपित्तः शोषगुल्माङ्गमर्दोर्ध्व श्वासकासः रोगणः विदार्यादिरयं हृद्यो ब्रह्मणो वातपित्तः शोषगुल्माङ्गमर्दोर्ध्व श्वासकासः रोगणः विदार्यादिरयं हृद्यो ब्रह्मणो वातपित्तः शोषगुल्माङ्गमर्दोर्ध्व श्वासकासः रोगणः
विजार्यादिरयं हृद्यो ब्रह्मणो वातपित्तः शोषगुल्माङ्गमर्दोर्ध्वश्वासकासः रोगणः सारिवोशीरकाश्मर्य मधुकशिशिरद्वयम् यष्टिपरूषकं हन्ति दाहपित्तास्रतृज्वरान् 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 पद्मकपुण्ड्रौ वृद्धितु गर्ध्यः शृङ्ग्यमृता दशजीवनसंज्ञाः स्तन्यकराघ्नन्तीरणपित्तम् प्रीणन जीवनबृंहणवृष्याः पद्मकपुण्ड्रौ वृद्धितु गर्ध्यः शृङ्ग्यमृता दशजीवनसंज्ञाः स्तन्यकराघ्नन्तीरणपित्तं प्रीणन जीवनबृंहणवृष्याः पद्मकपुण्ड्रौ वृद्धितु गर्ध्यः शृङ्ग्यमृता दशजीवनसंज्ञाः स्तन्यकराघ्नन्तीरणपित्तं प्रीणन जीवनबृंहणवृष्याः पद्मकपुण्ड्रौ वृद्धितु गर्ध्यः शृङ्ग्यमृता दशजीवनसंज्ञाः स्तन्यकराघ्नन्तीरणपित्तं प्रीणन जीवनबृंहणवृष्याः परूषकं वराद्राक्षा कट्फलं कतकात्फलं राजाह्वं दाडिमं शाकं तृण्मूत्रामयवातजित् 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 अञ्जनं फलिनीमांसि पद्मोत्पलरसाञ्जनं शैलामधुकनागाह्वं विषान्तर्दाहपित्तनुत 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 पटोलकटुरोहिणी चन्दनं
मधुस्रवगुडूचिपाठान्वितम् मधुस्रवगुडूचिपाठान्वितम् निहन्ति कफपित्तकुष्ठज्वरान् निहन्ति कफपित्तकुष्ठज्वरान् विषं वमिमरोचकं कामलाम् विषं वमिमरोचकं कामलाम् पटोलकटुरोहिणी चन्दनम् मधुस्रवगुडूचिपाठान्वितम् पटोलकटुरोहिणी चन्दनम् मधुस्रवगुडूचिपाठान्वितम् निहन्ति कफपित्तकुष्ठज्वरान् विषं वमिमरोचकं कामलाम् निहन्ति कफपित्तकुष्ठज्वरान् विषं वमिमरोचकं कामलाम् पटोलकटुरोहिणी चन्दनम् मधुस्रवगुडूचिपाठान्वितम् निहन्ति कफपित्तकुष्ठज्वरान् विषं वमिमरोचकं कामलाम् पटोलकटुरोहिणी चन्दनम् मधुस्रवगुडूचिपाठान्वितम् निहन्ति कफपित्तकुष्ठज्वरान् विषं वमिमरोचकं कामलाम् गुडूची पद्मकारिष्ट धानकारक्तचन्दनम् पित्तश्लेष्मज्वरच्छर्दि दाहतृष्णाघ्नमग्निकृत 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 आरग्वधेन्द्रयवपाटलिका कतिक्ता निम्बामृता मधुरसा स्रुववृक्षपाठाः भूनिम्बसैर्यकपटोलकरञ्जयुग्म सप्तच्छदाग्निसुषवी फलबाणघोण्टाः आरग्वधेन्द्रयवपाटलिका कतिक्ता निम्बामृता मधुरसा स्रुववृक्षपाठाः आरग्वधेन्द्रयवपाटलिका कतिक्ता निम्बामृता मधुरसा स्रुववृक्षपाठाः भूनिम्बसैर्यकपटोलकरञ्जयुग्म सप्तच्छदाग्निसुषवी फलबाणघोण्टाः भूनिम्बसैर्यकपटोलकरञ्जयुग्म सप्तच्छदाग्निसुषवी फलबाणघोण्टाः आरग्वधेन्द्रयवपाटलिका कतिक्ता निम्बामृता मधुरसा स्रुववृक्षपाठाः भूनिम्बसैर्यकपटोलकरञ्जयुग्म सप्तच्छदाग्निसुषवी फलबाणघोण्टाः आरग्वधेन्द्रयवपाटलिका कतिक्ता निम्बामृता मधुरसा स्रुववृक्षपाठाः भूनिम्बसैर्यकपटोलकरञ्जयुग्म सप्तच्छदाग्निसुषवी फलबाणघोण्टाः आरग्वधादिर्जयति छर्दिकुष्ठविषज्वरान् कफं कण्डूं प्रमेहं च दुष्टव्रणविशोधनः आरग्वधादिर्जयति छर्दिकुष्ठविषज्वरान्
आरग्वधादिर्जयति छर्दि कुष्ठविषज्वरान् कफं कण्डूं प्रमेहं च दुष्टव्रणविशोधनः कफं कण्डूं प्रमेहं च दुष्टव्रणविशोधनः आरग्वधादिर्जयति छर्दि कुष्ठविषज्वरान् कफं कण्डूं प्रमेहं च दुष्टव्रणविशोधनः आरग्वधादिर्जयति छर्दि कुष्ठविषज्वरान् कफं कण्डूं प्रमेहं च दुष्टव्रणविशोधनः असनति निशभूर्जश्वेतवाः प्रकीर्याः असनति निशभूर्जश्वेतवाः प्रकीर्याः खदिरकदरभण्डी शिंशिपामेश शृङ्ग्यः खदिरकदरभण्डी शिंशिपामेश शृङ्ग्यः त्रिहिमतलपलाशा जोङ्गकशाकशालो त्रिहिमतलपलाशा जोङ्गकशाकशालो क्रमुकधवकलिङ्गच्छागकर्णाश्वकर्णाः क्रमुकधवकलिङ्गच्छागकर्णाश्वकर्णाः असनति निशभूर्जश्वेतवाः प्रकीर्याः खदिरकदरभण्डी शिंशिपामेश शृङ्ग्यः असनति निशभूर्जश्वेतवाः प्रकीर्याः खदिरकदरभण्डी शिंशिपामेश शृङ्ग्यः त्रिहिमतलपलाशा जोङ्गकशाकशालौ क्रमुकधवकलिङ्गच्छागकर्णाश्वकर्णाः त्रिहिमतलपलाशा जोङ्गकशाकशालौ क्रमुकधवकलिङ्गच्छागकर्णाश्वकर्णाः असनति निशभूर्जश्वेतवाः प्रकीर्याः खदिरकदरभण्डी शिंशिपामेश शृङ्ग्यः त्रिहिमतलपलाशा जोङ्गकशाकशालौ क्रमुकधवकलिङ्गच्छागकर्णाश्वकर्णाः असनति निशभूर्जश्वेतवाः प्रकीर्याः खदिरकदरभण्डी शिंशिपामेश शृङ्ग्यः त्रिहिमतलपलाशा जोङ्गकशाकशालौ क्रमुकधवकलिङ्गच्छागकर्णाश्वकर्णाः असनादर्विजयते असनादर्विजयते श्वित्रकुष्ठकफक्रिमीन् श्वित्रकुष्ठकफक्रिमीन् पाण्डुरोगं प्रमेहं च पाण्डुरोगं प्रमेहं च मेदो दोषनिबर्हणः मेदो दोषनिबर्हणः असनादिर्विजयते श्वित्रकुष्ठकफक्रिमीन् असनादिर्विजयते श्वित्रकुष्ठकफक्रिमीन् पाण्डुरोगं प्रमेहं च मेदो दोषनिबर्हणः पाण्डुरोगं प्रमेहं च मेदो दोषनिबर्हणः असनादिर्विजयते श्वित्रकुष्ठकफक्रिमीन् पाण्डुरोगं प्रमेहं च मेदो दोषनिबर्हणः असनादिर्विजयते श्वित्रकुष्ठकफक्रिमीन् पाण्डुरोगं प्रमेहं च मेदो दोषनिबर्हणः वरुणसैर्यकयुग्मशतावरी वरुणसैर्यकयुग्मशतावरी दहनमोरटबिल्वविषाणिकाः दहनमोरटबिल्वविषाणिकाः विबृहति द्विकरञ्जयाद्वयम् विबृहति द्विकरञ्जयाद्वयम् बहलपल्लवदर्भरुजाकराः बहलपल्लवदर्भरुजाकराः वरुणसैर्यकयुग्मशतावरी दहनमोरटबिल्वविषाणिकाः वरुणसैर्यकयुग्मशतावरी दहनमोरटबिल्वविषाणिकाः विबृहति द्विकरञ्जयाद्वयम् बहलपल्लवदर्भरुजाकराः विबृहति द्विकरञ्जयाद्वयम् बहलपल्लवदर्भरुजाकराः वरुणसैर्यकयुग्मशतावरी दहनमोरटबिल्वविषाणिकाः विबृहति द्विकरञ्जयाद्वयम् बहलपल्लवदर्भरुजाकराः
वरुणसैर्यकयुग्मशतावरी दहनमोरटबिल्वविषाणिकाः बिबृहति द्विकरञ्जयाद्वयम् बहलपल्लवदर्भरुजाकराः वरुणादिः कफं मेदः मन्दाग्नित्वं नियच्छति आढ्यवातं शिरःशूलम् गुल्मं चान्तः सविद्रधिम् वरुणादिः कफं मेदो मन्दाग्नित्वं नियच्छति आढ्यवातं शिरःशूलं गुल्मं चान्तः सविद्रधिम् वरुणादिः कफं मेदो मन्दाग्नित्वं नियच्छति आढ्यवातं शिरःशूलं गुल्मं चान्तः सविद्रधिम् वरुणादिः कफं मेदो मन्दाग्नित्वं नियच्छति आढ्यवातं शिरःशूलं गुल्मं चान्तः सविद्रधिम् ऊषकस्तुत्थकं हिङ्गु काशीसद्वयसैन्धवम् सशिलाजतु कृच्छ्राश्म गुल्ममेदः कफापहम् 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 वेल्लन्तरारणिकबूकवृषाश्मभेद गोकण्टकेत्कटसहाचरबाणकाशाः वृक्षादनीनलकुशद्वयगुण्ठगुन्द्रा भल्लूकमोरटकुरण्टकरम्भपार्थाः वेल्लन्तरारणिकबूकवृषाश्मभेद गोकण्टकेत्कटसहाचरबाणकाशाः वेल्लन्तरारणिकबूकवृषाश्मभेद गोकण्टकेत्कटसहाचरबाणकाशाः वृक्षादनीनलकुशद्वयगुण्ठगुन्द्रा भल्लूकमोरटकुरण्टकरम्भपार्थाः वृक्षादनीनलकुशद्वयगुण्ठगुन्द्रा भल्लूकमोरटकुरण्टकरम्भपार्थाः वेल्लन्तरारणिकबूकवृषाश्मभेद गोकण्टकेत्कटसहाचरबाणकाशाः वृक्षादनीनलकुशद्वयगुण्ठगुन्द्रा भल्लूकमोरटकुरण्टकरम्भपार्थाः वेल्लन्तरारणिकबूकवृषाश्मभेद गोकण्टकेत्कटसहाचरबाणकाशाः वृक्षादनीनलकुशद्वयगुण्ठगुन्द्रा भल्लूकमोरटकुरण्टकरम्भपार्थाः वर्गो वीरतराद्योऽयं हन्ति वातकृतान् गदान् अश्मरी शर्करामूत्र
अश्मरी शर्करामूत्र कृच्छ्राघातरुजाहरः कृच्छ्राघातरुजाहरः वर्गो वीरतराद्योऽयं हन्ति वातकृतान् गदान् वर्गो वीरतराद्योऽयं हन्ति वातकृतान् गदान् अश्मरी शर्करामूत्र कृच्छ्राघातरुजाहरः अश्मरी शर्करामूत्र कृच्छ्राघातरुजाहरः वर्गो वीरतराद्योऽयं हन्ति वातकृतान् गदान् अश्मरी शर्करामूत्र कृच्छ्राघातरुजाहरः वर्गो वीरतराद्योऽयं हन्ति वातकृतान् गदान् अश्मरी शर्करामूत्र कृच्छ्राघातरुजाहरः रोध्रशाबरकरोध्रपलाशा रोध्रशाबरकरोध्रपलाशा जिङ्गिणी सरलकट्फलयुक्ताः जिङ्गिणी सरलकट्फलयुक्ताः कुत्सिताम्बकदलीगतशोकाः कुत्सिताम्बकदलीगतशोकाः शैलवालुपरिपेलवमोचाः शैलवालुपरिपेलवमोचाः रोध्रशाबरकरोध्रपलाशा जिङ्गिणी सरलकट्फलयुक्ताः रोध्रशाबरकरोध्रपलाशा जिङ्गिणी सरलकट्फलयुक्ताः कुत्सिताम्बकदलीगतशोका शैलवालुपरिपेलवमोचाः कुत्सिताम्बकदलीगतशोका शैलवालुपरिपेलवमोचाः रोध्रशाबरकरोध्रपलाशा जिङ्गिणी सरलकट्फलयुक्ताः कुत्सिताम्बकदलीगतशोका शैलवालुपरिपेलवमोचाः रोध्रशाबरकरोध्रपलाशा जिङ्गिणी सरलकट्फलयुक्ताः कुत्सिताम्बकदलीगतशोका शैलवालुपरिपेलवमोचाः एष रौद्रादिको नाम एष रौद्रादिको नाम मेदः कफहरो गणः मेदः कफहरो गणः योनिदोषहरस्तम्भी योनिदोषहरस्तम्भी वर्ण्यो विषविनाशनः वर्ण्यो विषविनाशनः एष रौद्रादिको नाम मेदः कफहरो गणः एष रौद्रादिको नाम मेदः कफहरो गणः योनिदोषहरस्तम्भी वर्ण्यो विषविनाशनः योनिदोषहरस्तम्भी वर्ण्यो विषविनाशनः एष रौद्रादिको नाम मेदः कफहरो गणः योनिदोषहरस्तम्भी वर्ण्यो विषविनाशनः एष रौद्रादिको नाम मेदः कफहरो गणः योनिदोषहरस्तम्भी वर्ण्यो विषविनाशनः अर्कालर्कौ नागदन्ती विशल्या अर्कालर्कौ नागदन्ती विशल्या भाङ्गीरास्ना वृश्चिकाली प्रकीर्या भाङ्गीरास्ना वृश्चिकाली प्रकीर्या प्रत्यक्पुष्पी पीततैलोदकीर्या प्रत्यक्पुष्पी पीततैलोदकीर्या श्वेतायुग्मं तापसानां च वृक्षः श्वेतायुग्मं तापसानां च वृक्षः अर्कालर्कौ नागदन्ती विशल्या भाङ्गीरास्ना वृश्चिकाली प्रकीर्या अर्कालर्कौ नागदन्ती विशल्या भाङ्गीरास्ना वृश्चिकाली प्रकीर्या प्रत्यक्पुष्पी पीततैलोदकीर्या श्वेतायुग्मं तापसानां च वृक्षः प्रत्यक्पुष्पी पीततैलोदकीर्या श्वेतायुग्मं तापसानां च वृक्षः अर्कालर्कौ नागदन्ती विशल्या भाङ्गीरास्ना वृश्चिकाली प्रकीर्या प्रत्यक्पुष्पी पीततैलोदकीर्या श्वेतायुग्मं तापसानां च वृक्षः अर्कालर्कौ नागदन्ती विशल्या
वैवल्या भाङ्गीरास्ता वृश्चिकाली प्रकीर्या प्रत्युत्पुष्पी पीततैलोदकीर्या श्वेतायुग्मं तापसानां च वृक्षः अयमर्कादिको वर्गः कफमेदो विशापः कृमिकुष्ठप्रशमनः विशेषाद्व्रणशोधनः अयमर्कादिको वर्गः कफमेदो विशापः कृमिकुष्ठप्रशमनो विशेषाद्व्रणशोधनः अयमर्कादिको वर्गः कफमेदो विशापः कृमिकुष्ठप्रशमनो विशेषाद्व्रणशोधनः अयमर्कादिको वर्गः कफमेदो विशापः कृमिकुष्ठप्रशमनो विशेषाद्व्रणशोधनः सुरसयुगफणिजं कालमालाविडङ्गं खरबुसवृषकर्णीकट्फलं कासमर्दः शवकसरसिभाङ्गी कार्मुका काकमाची कुलहलविषमुष्टि भूस्तृणो भूतकेशी सुरसयुगफणिजं कालमालाविडङ्गं खरबुसवृषकर्णीकट्फलं कासमर्दः सुरसयुगफणिजं कालमालाविडङ्गं खरबुसवृषकर्णीकट्फलं कासमर्दः शवकसरसिभाङ्गी कार्मुका काकमाची कुलहलविषमुष्टि भूस्तृणो भूतकेशी शवकसरसिभाङ्गी कार्मुका काकमाची कुलहलविषमुष्टि भूस्तृणो भूतकेशी सुरसयुगफणिजं कालमालाविडङ्गं खरबुसवृषकर्णीकट्फलं कासमर्दः शवकसरसिभाङ्गी कार्मुका काकमाची कुलहलविषमुष्टि भूस्तृणो भूतकेशी सुरसयुगफणिजं कालमालाविडङ्गं खरबुसवृषकर्णीकट्फलं कासमर्दः शवकसरसिभाङ्गी कार्मुका काकमाची कुलहलविषमुष्टि भूस्तृणो भूतकेशी सुरसादर्गणश्लेष्म मेदः कृमिनिषूदनः प्रतिश्याया रुचिश्वास कासघ्नो व्रणशोधनः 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 मुष्ककस्नुग्वराद्वीपि पलाशधवशिंशिपाः
गुल्ममेहाश्मरीपाण्डु गुल्ममेहाश्मरीपाण्डु मेदोषः कफशुक्रजित् मेदोर्षः कफशुक्रजित् मुष्ककस्नुग्वराद्वीपिपलाशधवशिंशिपाः मुष्ककस्नुग्वराद्वीपिपलाशधवशिंशिपाः गुल्ममेहाश्मरीपाण्डुमेदोषः कफशुक्रजित् गुल्ममेहाश्मरीपाण्डुमेदोषः कफशुक्रजित् मुष्ककस्नुग्वराद्वीपिपलाशधवशिंशिपाः गुल्ममेहाश्मरीपाण्डुमेदोषः कफशुक्रजित् मुष्ककस्नुग्वराद्वीपिपलाशधवशिंशिपाः गुल्ममेहाश्मरीपाण्डुमेदोषः कफशुक्रजित् वत्सकमूर्वा भाङ्गी कटुका वत्सकमूर्वा भाङ्गी कटुका मरीचं घुणप्रिया च गण्डीरम् मरीचं घृणप्रिया च गण्डीरम् एलापाठा जाजी कट्वङ्गफला एलापाठा जाजी कट्वङ्गफला जमोदसिद्धार्थवचाः जमोदसिद्धार्थवचाः वत्सकमूर्वा भाङ्गी कटुका मरीचं घुणप्रिया च गण्डीरम् वत्सकमूर्वा भाङ्गी कटुका मरीचं घृणप्रिया च गण्डीरम् एलापाठा जाजी कट्वङ्गफला जमोदसिद्धार्थवचाः एलापाठा जाजी कट्वङ्गफला जमोदसिद्धार्थवचाः वत्सकमूर्वा भाङ्गी कटुका मरीचं घुणप्रिया च गण्डीरम् एलापाठा जाजी कट्वङ्गफला जमोदसिद्धार्थवचाः वत्सकमूर्वा भाङ्गी कटुका मरीचं घृणप्रिया च गण्डीरम् एलापाठा जाजी कट्वङ्गफला जमोदसिद्धार्थवचाः जीरकहिङ्गुविडङ्गं पशु जीरकहिङ्गुविडङ्गं पशु गन्धा पञ्चकोलकं हन्ति गन्धा पञ्चकोलकं हन्ति चलकफमेदः पीनस चलकफमेदः पीनस गुल्मज्वरशूलदुर्नाम्नः गुल्मज्वरशूलदुर्नाम्नः जीरकहिङ्गुविडङ्गं पशुगन्धा पञ्चकोलकं हन्ति जीरकहिङ्गुविडङ्गं पशुगन्धा पञ्चकोलकं हन्ति चलकफमेदः पीनस गुल्मज्वरशूलदुर्नाम्नः चलकफमेदः पीनस गुल्मज्वरशूलदुर्नाम्नः जीरकहिङ्गुविडङ्गं पशुगन्धा पञ्चकोलकं हन्ति चलकफमेदः पीनस गुल्मज्वरशूलदुर्नाम्नः जीरकहिङ्गुविडङ्गं पशुगन्धा पञ्चकोलकं हन्ति चलकफमेदः पीनस गुल्मज्वरशूलदुर्नाम्नः वचा जलददेवाह्व वचा जलददेवाह्व नागरातिविषाभयाः नागरातिविषाभयाः हरिद्राद्वययष्ट्याह्व हरिद्राद्वययष्ट्याह्व कलशीकुटजोद्भवाः कलशीकुटजोद्भवाः वचाः जलददेवाह्व नागरातिविषाभयाः वचा जलददेवाह्व नागरातिविषाभयाः हरिद्राद्वययष्ट्याह्व कलशीकुटजोद्भवाः हरिद्राद्वययष्ट्याह्व कलशीकुटजोद्भवाः वचा जलददेवाह्व नागरातिविषाभयाः हरिद्राद्वययष्ट्याह्व कलशीकुटजोद्भवाः वचा जलददेवाह्व नागरातिविषाभयाः हरिद्राद्वययष्ट्याह्व कलशीकुटजोद्भवाः वचा हरिद्रादिगणौ वचा हरिद्रादिगणौ आमातीसारनाशनौ आमातीसारनाशनौ मेदः कफाढ्यपवन मेदः कफाढ्यपवन स्तन्यदोषनिबर्हणौ स्तन्यदोषनिबर्हणौ वचा हरिद्रादिगणा वामातीसारनाशनौ वचा हरिद्रादिगणा वामातीसारनाशनौ मेदः कफाढ्यपवनस्तन्यदोषनिबर्हणौ मेदः कफाढ्यपवनस्तन्यदोषनिबर्हणौ वचा हरिद्रादिगणा वामातीसारनाशनौ
मेदः कफाढ्यपवनस्तन्यदोषनिबर्हणौ वचाहरिद्रादिगणा वामातीसारनाशनौ मेदः कफाढ्यपवनस्तन्यदोषनिबर्हणौ प्रियङ्गुपुष्पाञ्जनयुग्मपद्माः प्रियङ्गुपुष्पाञ्जनयुग्मपद्माः पद्माद्रजो योजनवल्यनन्ता पद्माद्रजो योजनवल्यनन्ता मानद्रुमोमोचरसः समङ्गा मानद्रुमोमोचरसः समङ्गा पुन्नागशीतं मदनीयहेतुः पुन्नागशीतं मदनीयहेतुः प्रियङ्गुपुष्पाञ्जनयुग्मपद्माः पद्माद्रजो योजनवल्यनन्ता प्रियङ्गुपुष्पाञ्जनयुग्मपद्माः पद्माद्रजो योजनवल्यनन्ता मानद्रुमोमोचरसः समङ्गा पुन्नागशीतं मदनीयहेतुः मानद्रुमोमोचरसः समङ्गा पुन्नागशीतं मदनीयहेतुः प्रियङ्गुपुष्पाञ्जनयुग्मपद्माः पद्माद्रजो योजनवल्यनन्ता मानद्रुमोमोचरसः समङ्गा पुन्नागशीतं मदनीयहेतुः प्रियङ्गुपुष्पाञ्जनयुग्मपद्माः पद्माद्रजो योजनवल्यनन्ता मानद्रुमोमोचरसः समङ्गा पुन्नागशीतं मदनीयहेतुः अम्बष्ठामधुकं नमस्करी अम्बष्ठामधुकं नमस्करी नन्दीवृक्षपलाशकच्छुराः नन्दीवृक्षपलाशकच्छुराः रोध्रं धातकि बिल्वपेशिके रोध्रं धातकि बिल्वपेशिके कट्वङ्गः कमलोद्भवं रजः कट्वङ्गः कमलोद्भवं रजः अम्बष्ठामधुकं नमस्करी नन्दीवृक्षपलाशकच्छुराः अम्बष्ठामधुकं नमस्करी नन्दीवृक्षपलाशकच्छुराः रोध्रं धातकि बिल्वपेशिके कट्वङ्गः कमलोद्भवं रजः रोध्रं धातकि बिल्वपेशिके कट्वङ्गः कमलोद्भवं रजः अम्बष्ठामधुकं नमस्करी नन्दीवृक्षपलाशकच्छुराः रोध्रं धातकि बिल्वपेशिके कट्वङ्गः कमलोद्भवं रजः अम्बष्ठामधुकं नमस्करी नन्दीवृक्षपलाशकच्छुराः रोध्रं धातकि बिल्वपेशिके कट्वङ्गः कमलोद्भवं रजः गणौ प्रियङ्गं बष्ठादि गणौ प्रियङ्गं बष्ठादि पक्वातिसारनाशनौ पक्वातिसारनाशनौ सन्धानीयौ हितौ पित्ते सन्धानीयौ हितौ पित्ते व्रणानामपि रोपणौ व्रणानामपि रोपणौ गणौ प्रियङ्गं बष्ठादि पक्वातिसारनाशनौ गणौ प्रियङ्गं बष्ठादि पक्वातिसारनाशनौ सन्धानीयौ हितौ पित्ते व्रणानामपि रोपणौ सन्धानीयौ हितौ पित्ते व्रणानामपि रोपणौ गणौ प्रियङ्गं बष्ठादि पक्वातिसारनाशनौ सन्धानीयौ हितौ पित्ते व्रणानामपि रोपणौ गणौ प्रियङ्गं बष्ठादि पक्वातिसारनाशनौ सन्धानीयौ हितौ पित्ते व्रणानामपि रोपणौ मुस्तावचाग्निद्विनिशाद्वितिक्ता मुस्तावचाग्निद्विनिशाद्वितिक्ता भल्लातपाठा त्रिफला विशाख्याः भल्लातपाठा त्रिफला विशाख्याः कुष्ठं त्रुटिहैमवती च योनि कुष्ठं त्रुटिहैमवती च योनि स्तन्यामयघ्नामलपाचनाश्च
स्तन्यामयघ्नामलपाचनाश्च मुस्तावचाग्निद्विनिषाद्वितिक्ता भल्लातपाठा त्रिफला विशाख्याः मुस्तावचाग्निद्विनिषाद्वितिक्ता भल्लातपाठा त्रिफला विशाख्याः कुष्ठं त्रुटिहैमवती च योनिस्तन्यामयघ्नामलपाचनाश्च कुष्ठं त्रुटिहैमवती च योनिस्तन्यामयघ्नामलपाचनाश्च मुस्तावचाग्निद्विनिषाद्वितिक्ता भल्लातपाठा त्रिफला विशाख्याः कुष्ठं त्रुटिहैमवती च योनिस्तन्यामयघ्नामलपाचनाश्च मुस्तावचाग्निद्विनिषाद्वितिक्ता भल्लातपाठा त्रिफला विशाख्याः कुष्ठं त्रुटिहैमवती च योनिस्तन्यामयघ्नामलपाचनाश्च न्यग्रोधपिप्पलसदा फलरोध्रयुग्मम् न्यग्रोधपिप्पलसदा फलरोध्रयुग्मम् जम्बूद्वयार्जुनकपीतनसोमवल्काः जम्बूद्वयार्जुनकपीतनसोमवल्काः लक्षाम्रवञ्जुलपियालपलाशनन्दी लक्षाम्रवञ्जुलपियालपलाशनन्दी कोलीकदम्बविरला मधुकं मधुकम् कोलीकदम्बविरला मधुकं मधुकम् न्यग्रोधपिप्पलसदा फलरोध्रयुग्मम् जम्बूद्वयार्जुनकपीतनसोमवल्काः न्यग्रोधपिप्पलसदा फलरोध्रयुग्मम् जम्बूद्वयार्जुनकपीतनसोमवल्काः लक्षाम्रवञ्जुलपियालपलाशनन्दी कोलीकदम्बविरला मधुकं मधुकम् लक्षाम्रवञ्जुलपियालपलाशनन्दी कोलीकदम्बविरला मधुकं मधुकम् न्यग्रोधपिप्पलसदा फलरोध्रयुग्मम् जम्बूद्वयार्जुनकपीतनसोमवल्काः लक्षाम्रवञ्जुलपियालपलाशनन्दी कोलीकदम्बविरला मधुकं मधुकम् न्यग्रोधपिप्पलसदा फलरोध्रयुग्मम् जम्बूद्वयार्जुनकपीतनसोमवल्काः लक्षाम्रवञ्जुलपियालपलाशनन्दी कोलीकदम्बविरला मधुकं मधुकम् न्यग्रोधादर्गणो व्रण्यः न्यग्रोधादर्गणो व्रण्यः सङ्ग्राही भग्नसाधनः सङ्ग्राही भग्नसाधनः मेदः पित्तास्रतृड्डाः मेदः पित्तास्रतृड्डाः योनिरोगनिबर्हणः योनिरोगनिबर्हणः न्यग्रोधादर्गणो व्रण्यः सङ्ग्राही भग्नसाधनः न्यग्रोधादर्गणो व्रण्यः सङ्ग्राही भग्नसाधनः मेदः पित्तास्रतृड्डाः योनिरोगनिबर्हणः मेदः पित्तास्रतृड्डाः योनिरोगनिबर्हणः न्यग्रोधादर्गणो व्रण्यः सङ्ग्राही भग्नसाधनः मेदः पित्तास्रतृड्डाः योनिरोगनिबर्हणः न्यग्रोधादर्गणो व्रण्यः सङ्ग्राही भग्नसाधनः मेदः पित्तास्रतृड्डाः योनिरोगनिबर्हणः युग्मतुरुष्ककुष्ठफलिनी मांसी जलध्यामकम् येलायुग्मतुरुष्ककुष्ठफलिनी मांसी जलध्यामकम् स्पृक्काचोरकचोचपत्रतगरस्थौणेयजातिरसाः स्पृक्काचोरकचोचपत्रतगरस्थौणेयजातिरसाः शुक्तिर्व्याघ्रनखोमराह्वमगुरुः श्रीवासकः कुङ्कुमम्
शुक्तिर्व्याघ्रनखोमराह्वमगुरुः श्रीवासकः कुङ्कुमम् चण्डागुग्गुलुदेवधूपखपुराः पुन्नागनागाः वयम् चण्डागुग्गुलुदेवधूपखपुराः पुन्नागनागाः वयम् एलायुग्मतुरुष्ककुष्ठफलिनी मांसी जलध्यामकम् स्पृक्काचोरकचोचपत्रतगरस्थौणेयजातिरसाः एलायुग्मतुरुष्ककुष्ठफलिनी मांसी जलध्यामकम् स्पृक्काचोरकचोचपत्रतगरस्थौणेयजातिरसाः शुक्तिर्व्याघ्रनखोमराह्वमगुरुः श्रीवासकः कुङ्कुमम् चण्डागुग्गुलुदेवधूपखपुराः पुन्नागनागाः वयम् शुक्तिर्व्याघ्रनखोमराह्वमगुरुः श्रीवासकः कुङ्कुमम् चण्डागुग्गुलुदेवधूपखपुराः पुन्नागनागाः वयम् एलायुग्मतुरुष्ककुष्ठफलिनी मांसी जलध्यामकम् स्पृक्काचोरकचोचपत्रतगरस्थौणेयजातिरसाः शुक्तिर्व्याघ्रनखोमराह्वमगुरुः श्रीवासकः कुङ्कुमम् चण्डागुग्गुलुदेवधूपखपुराः पुन्नागनागाः वयम् एलायुग्मतुरुष्ककुष्ठफलिनी मांसी जलध्यामकम् स्पृक्काचोरकचोचपत्रतगरस्थौणेयजातिरसाः शुक्तिर्व्याघ्रनखोमराह्वमगुरुः श्रीवासकः कुङ्कुमम् चण्डागुग्गुलुदेवधूपखपुराः पुन्नागनागाः वयम् एलादिको वातकफौ एलादिको वातकफौ विषं च विनियच्छति विषं च विनियच्छति वर्णप्रसादनः कण्डू वर्णप्रसादनः कण्डू पिटिकाकोठनाशनः पिटिकाकोठनाशनः एलादिको वातकफौ विषं च विनियच्छति एलादिको वातकफौ विषं च विनियच्छति वर्णप्रसादनः कण्डू पिटिकाकोठनाशनः वर्णप्रसादनः कण्डू पिटिकाकोठनाशनः एलादिको वातकफौ विषं च विनियच्छति वर्णप्रसादनः कण्डू पिटिकाकोठनाशनः एलादिको वातकफौ विषं च विनियच्छति वर्णप्रसादनः कण्डू पिटिकाकोठनाशनः श्यामादन्ती द्रवन्ती क्रमुककुटरणाशङ्खिनी चर्मसाह्वा श्यामादन्ती द्रवन्ती क्रमुककुटरणाशङ्खिनी चर्मसाह्वा स्वर्णक्षीरी गवाक्षी शिखरिरजनकच्छिन्नरोहाकरञ्जाः स्वर्णक्षीरी गवाक्षी शिखरिरजनकच्छिन्नरोहाकरञ्जाः बस्तान्त्री व्याधिघातो बहलबहुरसस्तीक्ष्णवृक्षात् फलानि बस्तान्त्री व्याधिघातो घातो बहलबहुरसस्तीक्ष्णवृक्षात् फलानि श्यामाद्यो हन्ति गुल्मं विषमरुचिकफौ हृद्रुजं मूत्रकृच्छ्रम् श्यामाद्यो हन्ति गुल्मं विषमरुचिकफौ हृद्रुजं मूत्रकृच्छ्रम् श्यामादन्ती द्रवन्ती क्रमुककुटरणाशङ्खिनी चर्मसाह्वा स्वर्णक्षीरी गवाक्षी शिखरिरजनकच्छिन्नरोहाकरुञ्जाः श्यामादन्ती द्रवन्ती क्रमुककुटरणाशङ्खिनी चर्मसाह्वा स्वर्णक्षीरी गवाक्षी शिखरिरजनकच्छिन्नरोहाकरञ्जाः बस्तान्त्री व्याधिघातो बहलबहुरसस्तीक्ष्णवृक्षात् फलानि
श्यामाद्यो हन्ति गुल्मं विषमरुचिकफौ हृद्रुजं मूत्रकृच्छ्रम् बस्तान्त्री व्याधिघातो बहलबहुरसस्तीक्ष्णवृक्षात् फलानि श्यामाद्यो हन्ति गुल्मं विषमरुचिकफौ हृद्रुजं मूत्रकृच्छ्रम् श्यामादन्ती द्रवन्ती क्रमुककुटरणा शङ्खिनी चर्मसाह्वा स्वर्णक्षीरी गवाक्षी शिखरिरजनकच्छिन्नरोहाकरञ्जाः बस्तान्त्री व्याधिघातो बहलबहुरसस्तीक्ष्णवृक्षात् फलानि श्यामाद्यो हन्ति गुल्मं विषमरुचिकफौ हृद्रुजं मूत्रकृच्छ्रम् श्यामादन्ती द्रवन्ती प्रमुखकुटरणा शङ्खिनी चर्मसाह्वा स्वर्णक्षीरी गवाक्षी शिखरिरजनकच्छिन्नरोहाकरञ्जाः बस्तान्त्री व्याधिघातो बहलबहुरसस्तीक्ष्णवृक्षात् फलानि श्यामाद्यो हन्ति गुल्मं विषमरुचिकफौ हृद्रुजं मूत्रकृच्छ्रम् त्रयस्त्रिंशदिति प्रोक्ताः वर्गास्तेषु त्वलाभतः युञ्ज्यात् तद्विधमन्यच्च द्रव्यं जह्यादयौगिकम् त्रयस्त्रिंशदिति प्रोक्ता वर्गास्तेषु त्वलाभतः युञ्ज्यात् तद्विधमन्यच्च द्रव्यं जह्यादयौगिकम् त्रयस्त्रिंशदिति प्रोक्ता वर्गास्तेषु त्वलाभतः युञ्ज्यात् तद्विधमन्यच्च द्रव्यं जह्यादयौगिकम् त्रयस्त्रिंशदिति प्रोक्ता वर्गास्तेषु त्वलाभतः युञ्ज्यात् तद्विधमन्यच्च द्रव्यं जह्यादयौगिकम् एते वर्गा दोषदूष्याद्यपेक्ष्य कल्कक्वाथस्नेहलेहादियुक्ताः पानेन स्येन्वासनेऽन्तर्बहिर्वा लेपाभ्यङ्गैर्घ्नन्ति रोगान् सुकृच्छ्रान् एते वर्गा दोषदूष्याद्यपेक्ष्य कल्कक्वाथस्नेहलेहादियुक्ताः एते वर्गा दोषदूष्याद्यपेक्ष्य कल्कक्वाथस्नेहलेहादियुक्ताः पानेन स्येन्वासनेऽन्तर्बहिर्वा लेपाभ्यङ्गैर्घ्नन्ति रोगान् सुकृच्छ्रान् पानेन स्येन्वासनेऽन्तर्बहिर्वा लेपाभ्यङ्गैर्घ्नन्ति रोगान् सुकृच्छ्रान् एते वर्गा दोषदूष्याद्यपेक्ष्य कल्कक्वाथस्नेहलेहादियुक्ताः पानेन स्येन्वासनेऽन्तर्बहिर्वा लेपाभ्यङ्गैर्घ्नन्ति रोगान् सुकृच्छ्रान् एते वर्गा दोषदूष्याद्यपेक्ष्य कल्कक्वाथस्नेहलेहादियुक्ताः पानेन स्येन्वासनेऽन्तर्बहिर्वा लेपाभ्यङ्गैर्घ्नन्ति रोगान् सुकृच्छ्रान् इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने शोधनादिगणसङ्ग्रहो नाम 15 अध्यायः।